अथ श्री शांति पाठ स्तोत्रम्। सं नो मित्रः सं वरुणः सं नो भवत्वर्यमा सं नः इन्द्रो बृहस्पतिः सं नो विष्णुरुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्रक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। शं नो मित्रः सं वरुणः सं नो भवत्वर्यमा सं नः इन्द्रो बृहस्पतिः शं नो विष्णुरुरुक्रमः। नमो ब्रह्मणे नमस्तो वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावेत् तद्मृक्तारमावेत् आविन्माम् आवेदक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। ॐ ॐ सहना भवतु सहनो भुनक्तु सह वीर्यकरावहै तेजस्विनावधीतमस्तु मा विदिष्वावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो वाचे याचोदिता याचानोदिता तस्य वाचे नमो नमो वाचे नमो वाचस्पतये नमः। ऋषिभ्यो मन्त्रकृतभ्यो मन्त्रपतिभ्यो मामां ऋषयो मन्त्रकृतो मन्त्रपतयः परादुर्माहमेष मन्त्रकृतो मन्त्रपतिं परादां वैश्वदेवीं वाचमुद्याशं शिवामदस्ताजुष्टां देवेभ्यः सर्वं मे द्योः सर्वपृथिवी सर्वविश्वमिदं जगत् देवेभ्यः सर्वमेद्योः सर्वपृथिव्यो सर्वविश्वमिदं जगत् शर्मं चन्द्रश्च सूर्यश्च सर्वब्रह्मा प्रजापतिभूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तराणमासु उपस्तरणं मे प्रजाये पशूनां भूयादुपस्तरणमहं प्रजाये पशूनां भूयाशं प्राणापानो मृत्योमर्पतं प्राणापानो मामाहसिष्टं मधुमनिष्य मधुजनिष्य मधुवक्षयामि मधुवदिष्यामि मधुमतिपतेभ्यो वाचमुद्याशं शुश्रूषिण्यं मनुष्येभ्यस्तं मा देवा अवन्तो शोभाय पितरो नु मदन्तु। ॐ शान्तिः शान्तिः शान्तिः। ॐ ॐ तक्षयोरावृणीमहे गातुं यज्ञाय गातुं प्रियज्ञपतये देवी स्वस्तिरस्तु नः स्वस्ति मानुष्येभ्यः उध्वं जिगातु भेषजं सं नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः।